श्रीगणेशाय नमः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम। ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ते विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम। ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ते विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम। ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि
तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम ॐ हनुमाञ्जनीसूनो
वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे
रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम। ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज। कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम। ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज। कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम। ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना
यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत्युयं मम ॐ हनुमाञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेप्यैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतां यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्याष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्